असौ यो वसर्पते नीलग्रीवो विलोहितः उतैनं गोपा अदृशन् अदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडज्ञातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीधुषे अथो ये अस्य सत्त्वानोऽहम् तेभ्यो करन्नमः प्रमुञ्जधन्वनस्त्वम् उभयोरात्नियोर्ज्याम् याश्च ते हस्त इषवः पराता भगवो वप अवतप्यधनुस्त्वगम् सहस्राक्षशते शुधे निषेव्य शल्यानां मुखा शिवो नः सुमना भव विज्यं धनुक्कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निशं गतिः
हेतिर्मेडुष्टम हस्ते बभूव ते धनुः तयास्मान् विश्वत त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधाय अनातताय धृष्णवे उभाभ्याम् उत ते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिः अस्मान् वृणक्तु विश्वतः अथो यगिषुधिः तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम